அன்பார்ந்த மெய்யன்பர்களே, முத்தமிழ் கலைக்களஞ்சியம் சார்பில் தை மாத வெள்ளிக்கிழமைகளின் ஸ்ரீ அம்பாள் ஸ்ரீ ஆண்டாள் அபிஷேக ஆராதனைகளை கண்டு சகல சௌபாக்கியமும் ஐஸ்வர்யமும் பெற உங்களுக்காக இங்கே வழங்குகிறோம். ஸ்ரீ காஞ்சி காமாட்சி அம்மன் கோயில் கோபூஜை தரிசனம். கிரகம் பாந்தவ சர்வமே தத்தி ஜாதம் மனश्चेन्न लग्नं गुरोरङ्घ्रि पत्नी ततः किं ततः किं ततः किं ततः किम् षडङ्गादिवेदो मुखे शास्त्रविद्या कवित्वादिगद्यं सुपद्यं करोति मनश्चेन्न लग्नं गुरोरङ्घ्रि पत्नी ततः किं ततः किं ततः किं ततः किम् திருநாங்கூர் திவ்யதேச ஸ்ரீ அலர்மேலு மங்கா தாயார் சமேத ஸ்ரீ அண்ணன் பெருமாள் தரிசனம். मनश्चेन्न लग्नं गुरोरङ्घ्रि पत्नी ततः किं ततः किं ततः किं ततः किम् षडङ्गादिवेदो मुखे शास्त्रविद्या कवित्वादिगद्यं सुपद्यं करोति मनश्चेन्न लग्नं गुरोरङ्घ्रि पत्नी ततः किं ततः किं ततः किं ततः किम् कलत्रं धनं पुत्र पौत्रा. திருநெல்வேலி மாவட்டம் கடையம் ஸ்ரீ நித்ய கல்யாணி அம்மன் அபிஷேக ஆராதனை. मनश्चेन्न लग्नं गुरोरङ्घ्रि पत्नी ततः किं ततः किं ततः किं ततः किम् षडङ्गादिवेदो मुखे शास्त्रविद्या कवित्वादिगद्यं सुपद्यं करोति मनश्चेन्न लग्नं गुरोरङ्घ्रि पत्नी ततः किं ततः किं ततः किं ततः किम् कलत्रं धनं पुत्र पौत्रादि सर्वं गृहं बान्धव सर्वमेतद्धि जातम् मनश्चेन्न लग्नं गुरोरङ्घ्रि पत्नी ततः किं ततः किं ततः किं ततः किम् தை வெள்ளி அம்பாள் அபிஷேக ஆராதனை. वेदो मुखे शास्त्रविद्या कवित्वादिगद्यं सुपद्यं करोति मनश्चेन्न लग्नं गुरोरङ्घ्रि पत्नी ततः किं ततः किं ततः किं ततः किम् कलत्रं धनं पुत्र पौत्रादि सर्वं गृहं बान्धव सर्वमेतद्धि जातम् मनश्चेन्न लग्नं गुरोरङ्घ्रि पत्नी ततः किं ततः किं ततः किं ततः किम् षडङ्गादिवेदो मुखे शास्त्रविद्या कवित्वादिगद्यं सुपद्यं करोति मनश्चेन्न लग्नं गुरोरङ्घ्रि पत्नी ततः किं ततः किं ततः किं ततः किम् कलत्रं धनं पुत्र पौत्रादि सर्वं गृहं बान्धव सर्वमेतद्धि जातम् मनश्चेन्न लग्नं गुरोरङ्घ्रि पत्नी ततः किं ततः किं ततः किं ततः किम् षडङ्गादिवेदो मुखे
கொடுங்கலூர் பகவதி அம்மன் தீபாராதனை. कलत्रं धनं पुत्रपौत्रादि सर्वं गृहं बान्धव सर्वमेतद्धि जातम् मनश्चेन्न लग्नं गुरोरङ्घ्रिपत्नी ततः किं ततः किं ततः किं ततः किम् षडङ्गादिवेदो मुखे शास्त्रविद्या कवित्वादिगद्यं सुपद्यं करोति मनश्चेन लग्नं அம்பாள் தாயாரின் அபிஷேக ஆராதனைகள். किं ततः किम् कलत्रं धनं पुत्रपौत्रादि सर्वं गृहं बान्धव सर्वमेतद्धि जातम् मनश्चेन्न लग्नं गुरोरङ्घ्रिपत्नी ततः किं ततः किं ततः किं ततः किम् षडङ्गादिवेदो मुखे शास्त्रविद्या कवित्वादिगद्यं सुपद्यं करोति मनश्चेन लग्नं गुरोरङ्घ्रिपत्नी ततः किं ततः किं ततः किं ततः किम् कलत्रं धनं पुत्रपौत्रादि सर्वं गृहं बान्धव सर्वमेतद्धि जातम् मनश्चेन्न लग्नं गुरोरङ्घ्रिपत्नी ततः किं ततः किं ततः किं ततः किम् षडङ्गादिवेदो मुखे शास्त्रविद्या कवित्वादिगद्यं सुपद्यं करोति मनश्चेन लग्नं गुरोरङ्घ्रिपत्नी ततः किं ततः किं ततः किं ततः किम् कलत्रं धनं पुत्रपौत्रादि सर्वं गृहं बान्धव सर्वमेतद्धि जातम् मनश्चेन्न लग्नं गुरोरङ्घ्रिपत्नी ततः किं ततः किं ततः किं ततः किम् षडङ्गादिवेदो मुखे शास्त्रविद्या कवित्वादिगद्यं सुपद्यं करोति मनश्चेन लग्नं गुरोरङ्घ्रिपत्नी ततः किं ततः किं ततः किं ततः किम् कलत्रं धनं पुत्रपौत्रादि सर्वं गृहं बान्धव सर्वमेतद्धि जातम् मनश्चेन्न लग्नं गुरोरङ्घ्रिपत्नी ततः किं ततः किं ततः किं ततः किम् षडङ्गादिवेदो मुखे शास्त्रविद्या कवित्वादिगद्यं सुपद्यं करोति मनश्चेन लग्नं गुरोरङ्घ्रिपत्नी ततः किं ततः किं ततः किं ततः किम् कलत्रं धनं पुत्रपौत्रादि सर्वं गृहं बान्धव सर्वमेतद्धि जातम् मनश्चेन्न लग्नं गुरोरङ्घ्रिपत्नी ततः किं ततः किं ततः किं ततः किम्